नमस्कारः। स्वागतवचः पूर्वं समेषां दर्शकानां भूयो भूयः अभिनन्दनम्। अहमस्मि नारायणदत्तः। अहं च अस्मि रेखा। वर्षपूर्ति पूर्वा अपूर्वा इयं वार्तावली अद्य 59 अङ्कम् आपन्ना। प्रतिसप्ताहं नवालङ्कारैः रम्यताम् आदधति, सुरुचिं च सम्पोषयन्ति इयं संस्कृतिस्वाभिमानसाधिका सिद्धेत् इति प्रयतामहे सततं वयम्। स्वाभिमान सम्मानादि भाव प्रसारकः कार्यक्रमोऽयम् उत्तम प्रकृतिकः सन् अभ्युत्कर्षम् आपद्येत। अवश्यं सम्मानापमानादि प्रसङ्गेषु अविचलत्वमेव उत्तम प्रकृतिमत्वम् एतदेव प्रख्यापयति अस्मदीयं सुभाषितम्। न प्रहृष्यति सम्माने नापमाने च कुप्यते, न क्रुद्धः परुषं ब्रूयात् स वै साधुत्तमः स्मृतः। जो सम्मान से गर्वित नहीं होता, अपमान से क्रोधित नहीं होता और क्रोधित होकर भी जो कठोर नहीं बोलता, वह व्यक्ति ही श्रेष्ठ होता है। He is the noblest who does not inflate with pride when showered with honor, nor does he seethe in anger when faced with insult. Even when he is angry, he does not speak harsh words. उत्तमानुत्तमयोः सम्मिश्ररूपा हि सांसारिकी प्रवृत्तिः। अस्याश्चैव प्रतिबिम्बं परिपश्यामो वयं नानाविधवार्तासु। अत्र तु समयेन आबद्धा अपि वयं सर्वविधवार्तानामेव संकलनाय प्रतिबद्धाः प्रवाहि वार्तासु। चिरप्रतीक्षितं वस्तुसेवाकर विधेयकं राज्यसभया अभ्युपगतम्। अत्रावसरे वित्तमन्त्रिणा अरुण जेट्लिना उदीरितं यदनेन विधेयकेन राज्यानि भूयोऽपि सशक्तानि भविष्यन्ति, सममेव च केन्द्रराज्यप्रशासनानां राजस्ववृद्धिरपि सम्भवति। केन्द्रीय गृहमन्त्रिणा राजनाथसिंहेन आतङ्कवादिनां मरणस्य हुतात्मरूपेण गौरवाङ्कनमभिलक्ष्य पाकिस्तानं निर्भर्त्सितम्। इस्लामाबादे सार्क इति दक्षिणैशिया क्षेत्रीय संघटनस्य सदस्यराष्ट्राणां गृहमन्त्रिसम्मेलनं सम्बोधयता अनेन आतङ्कवाद प्रोत्साहकानि अभिकरणानि राष्ट्राणि लोकांश्च विरुध्य कठोरशास्तेः आवश्यकता प्रतिपादिता। असमराज्ये कोक्राझार जनपदे आतङ्कवादिभिः विहिताक्रमणे 14 जनाः कालग्रासीभूताः, 20 व्रणिताः। सुरक्षाबलीयभटैः एकः आतङ्कवादी व्यापादितः। NDBFS संघटनेन अस्मिन् आक्रमणे स्वीयसंलिप्तिः प्रत्याख्याता। प्रशासनेन आगामि स्वाधीनतादिवसं समस्तेऽपि देशे उत्सवत्वेन आयोजयितुं निर्णीतम्। केन्द्रीय सूचना प्रसारणमन्त्री वेङ्कय्या नायडू व्यज्ञापयत् यत् ऑगस्ट मासस्य 9 दिनाङ्कात् आरभ्य 70 साल आजादी याद करो कुर्बानी इति कार्यक्रमः आयोजयिष्यते। कार्यक्रमोऽयं प्रधानमन्त्रिणा उद्घाटयिष्यते। विजय रूपानी गुजरातस्य नूतनः मुख्यमन्त्री भविष्यति। अतः प्राग् आनन्दीबेन पटेल वर्यया निजत्यागपत्रं दलाध्यक्षाय ततश्च राज्यपालाय समर्पितम्। नेपाले CPN माओवादी नेता पुष्पकमलदहल प्रचण्डः नूतन प्रधानमन्त्रित्वेन प्रतिज्ञापितः। 5 मन्त्रिणश्चापि प्रतिश्राविताः। प्रचण्डः नेपालस्य 49 प्रधानमन्त्री प्रचितः। तमिलनाडुराज्ये कोयम्बटूरे विद्यालये छात्रैः विस्मयावह विश्वकीर्तिमान स्थापकः एकः प्रयासो विहितः। तत्र हि 800 छात्रैः होराद्वयं यावत् वेदपाठो विहितः। अस्मिन् कार्यक्रमे सर्वधर्माणां छात्राः सहभागिनः आसन्। ब्राजीलस्य रियो डी जेनेरियो नगरे क्रीडानां महाकुम्भस्य ओलम्पिक महोत्सवस्य भव्यः आरम्भः सञ्जातः। 17 दिवसव्यापिनि अस्मिन् खेलमहाकुम्भे 2,200 देशानां प्रायशः 10,500 क्रीडकाः भागं भजन्ति। साम्प्रतमेव आरब्धमस्ति वर्तमानशताब्दस्य 16 वार्षिकं रियो ओलम्पिक्स् इति क्रीडाकुम्भमेलकरूपं बृहदायोजनम्। तत्र च उद्घाटनसमारोहोऽपि अतीव भव्यः आलक्षितः। ऐषमः 31 ओलम्पिकायोजने भारतीयं दलमपि सोत्साहं भागं गृह्णाति। अत्र हि भारतीयक्रीडकानां सन्नद्धता कीदृशी, तेषां श्रेष्ठप्रदर्शनसम्भावना च कियती, एतदेव सर्वम् उद्दिश्य प्रस्तूयते वृत्तमेकम्।
Esgrima 1900. साम्प्रतं रियो नगर्यां समायोज्यमानाय रियो ओलम्पिक क्रीडा महोत्सवाय भारतेन 18% सदस्यात्मकं क्रीडकदलं सम्प्रेषितमस्ति। एतद्धि भारतस्य साम्प्रतं यावत् प्रेषितेषु दलेषु बृहत्तमं दलम् अस्ति। भारतेन लक्ष्यवेधने, मल्लक्रीडायां, मुष्टामुष्टि स्पर्धायां, टेनिस द्वन्द्वे च इति क्रीडासु सर्वाधिकपदकानाम् अर्जनम् आशास्यते। एतदतिरिच्य भारतीय हॉकी दलात् 80-120-शततमवर्षीय मॉस्को ओलम्पिक स्पर्धायां पदकार्जनात् अनन्तरं पदकार्जनम् आशास्यते। तत्रैव भारतीय महिला हॉकी दलेन प्रायशः दशकाब्दानन्तरं ओलम्पिक क्रीडाय योग्यतापादनं कृतम्। महिला हॉकी दलस्य ओलम्पिक आयोजने क्रीडनम् अस्मभ्यं गौरवाय कल्पते। भारतीय लक्ष्य वेधन प्रवीणैः वस्तुतः अन्ताराष्ट्रिय स्तरः अधिगतः। कतिपये भारतीय लक्ष्य वेधकास्तु विश्व मानाङ्कने प्रथम स्थान भाजनीभूताः सन्ति। ऐषमः पर्याये भारतीय लक्ष्य वेधकेषु बीजिंग ओलम्पिक आयोजने स्वर्ण पदक विजेतुः अभिनव बिन्द्रायाः नेतृत्वे जीतू रॉयः, गगन नारंगः, गुरुप्रीत सिंह, चैन सिंह, मेराज अहमद खानः, प्रकाश नान जप्पा, महिला लक्ष्य वेधन निपुणा अपूर्वी चंदेला च रियो ओलम्पिक आयोजने भागं भजितुं योग्यतापादनं कृतवन्तः। मल्लक्रीडायां भारतेन लन्दने पदकद्वयम् अधिगतम् आसीत्। सुशीलेन रजतं, योगेश्वर दत्तेन च कांस्यम्। किन्तु अस्मिन् पर्याये सुशीलः योग्यतापादने सफलो नैव जातः। परन्तु नरसिंह यादवः सर्वाः बाधाः उत्तीर्य रियो गन्तुं सफलितो जातः। अतः सम्प्रति नरसिंहात् पदकं देशेन आशास्यते। मुष्टामुष्टि क्रीडायां भारतस्य शिवथापा, मनदीप जांगड़ा, सुमित सांगवानः, गौर बिधूड़ी सदृशाः उत्कृष्टाः क्रीडकाः वर्तन्ते। एतेषु सर्वशिरोधि विराजमाना अस्ति लंदन ओलम्पिक आयोजने कांस्य पदकं विजेत्री मैरी कॉमः। सा अपि स्वर्ण पदकम् अधिगन्तुं प्रयतिष्यते। धनुषा लक्ष्य वेधने दीपिकायाः नेतृत्वे पदकस्य आशा वर्तते। बैडमिंटन स्पर्धायामपि भारतस्य साइना नेहवालः, पीवी सिन्धुश्च पदकार्जनाय पूर्णतः समर्थे वर्तेते। टेनिस क्रीडायां सानिया मिर्जातः लिएंडर पेस्तश्च देशाय पदकस्य आशा वर्तते। भारतीय क्रीडकानाम् उत्साह दर्शनेन सज्जतावलोकनेन च इदम् आशास्यते यत् रियो ओलम्पिक आयोजने भारतं साम्प्रतं यावत् प्रदर्शितेषु सर्वश्रेष्ठं प्रदर्शनं प्रदर्श्य आभिलेख्यानि पदकानि अर्जयिष्यति। नयनरम्यमिदं क्रीडा संसार वैभवं नैकदेशानामिव अस्माकं देशेऽपि विविधक्रीडानां संस्कृतिसमुद्घोषः सम्भवेत्, सर्वत्र मूर्धन्यत्वं समाप्नुयात् अस्मदीयं भारतम् इति आशान्वितः अहम्। अलमलम् आशापाशवितानेन आशोत्कण्ठाबद्धास्तु यत्र कुत्रापि समारोपणमेव आरभन्ते। आशोत्कण्ठाबद्धाः समारोपणं किमपरं चिन्तयति भवती? कालिदासीयं मेघं यक्षव्यवहारं च अवगतं किमपि? अवगतं। मेघदूते वर्णितः आशोत्कण्ठाबद्धः अभिशप्तो यक्षः दूतत्वेन समारोपितश्च मेघः स्मर्यते। आम्, सम्यक् अवहितम्। अचिरमेव दिल्ली संस्कृताकादम्यापि मेघदूतम् आधृत्यैव नृत्यनाटिका एका समायोजिता। संस्कृत काव्य परंपरा ही अतीव समृद्धा। अस्यामेव काव्य परंपरायाम् अभूवन् नैके महाकवयः। तेषु अन्यतमः वर्तते कविकुल गुरुः कालिदासः।
प्रकृतिभावशृङ्गारादिरचनासु निष्णातस्य अस्य महाकवेः मेघदूतनामधेयं गीतिकाव्यं विरहगीतिकारूपेण विश्वस्मिन्नपि विश्वे सुप्रसिद्धमस्ति। कथमपि पुरः कौतुकादान हेतो। संस्कृत भाषा प्रचाराय संलग्नया दिल्ली संस्कृताकादम्या संस्कृत युवोत्सव प्रसंगे मेघदूतमाधारीकृत्य नृत्यनाटिकायाः मञ्चनं समायोजितमासीत्। मेघदूतं गीतिकाव्यं किं वा दूतकाव्यं यस्य नायकः यक्षः वर्तते। स्वकर्तव्यप्रमादात् कुबेरशापग्रस्तः कश्चित् कामार्तः यक्षः आषाढस्य प्रथमदिवसे मेघं दूतत्वेन परिकल्प्य स्वप्रेमिकायै अलकापुर्यां विरहसन्देशं प्रेषयति। संदेशार्थः वपटुकर्णैः प्राणिभिः प्राप्नीयः इत्युक्त्यादपरिगणयन् गुह्यकस्तं ययाचे कामार्ता हि प्रकृतिकृपणाश्चेतना चेतनेषु। मेघकृते मनःसन्देशवर्णनं, नायिकावर्णनं, मार्गे आगतानां स्थानानां च वर्णनम् अतिमर्मस्पर्शिरीत्या कालिदासः अकारि। मेघदूतस्य भागद्वयं वर्तते, पूर्वमेघः उत्तरमेघश्च। उभाभ्यामपि भागाभ्यां मुख्यपद्यानां सङ्कलनं कृत्वा एषा नृत्यनाटिका प्रस्तुतासीत्। लोचनैः पीयमानः सद्यः शिरोत्कशनसुरभिक्षेत्रमारुह्यमानम्। अस्याः प्रस्तुतिः तत्कार परफॉर्मिंग आर्ट्स इति समवाय सदस्यैः प्रस्तुता। दिल्ल्यां दिल्ली संस्कृताकादम्या संस्कृत युवोत्सव प्रसंगे एका नृत्यनाटिका प्रस्तुतिः समायोजिता। अस्याः नृत्यनाटिकायाः मुख्यविषयः कालिदासविरचितं मेघदूतमस्ति। कार्यक्रमेऽस्मिन् संस्कृतजगतः नैके गणमान्याः उपस्थिताः अभूवन्। छायाङ्कनकारेण राजेश रिखिना सह अहं गवीश द्विवेदी, वार्तावली वृत्तं DD न्यूज़। शोभना प्रस्तुतिः। परं चिन्तयामि यत् आसीद् यक्षः एकः, मेघश्चैकः, स्युः मेघाः अन्ये यक्षाश्चापि। किमर्थमिदं कवित्वम् आरब्धं? कवित्वं नहि, अहं तु एवमेव केवलं कवयामि, सरलसंस्कृतशिक्षणक्रमं च वयामि। नमस्कारः, स्वागतम् अत्र वार्तावल्याः संस्कृतशिक्षणक्रमे। प्रथमं तावत् पुनरावृत्तिः। एषा एका पत्रिका, एषा एका पत्रिका, एतः तिस्रः पत्रिका, एतः कति पत्रिकाः? एषः तिस्रः पत्रिकाः, एषः एकः चषकः, एषः एकः चषकः, एते त्रयः चषकाः, एते त्रयः चषकाः, एषा एका लेखनी, एषा एका लेखनी, एता तिस्रः लेखन्यः, एतः कति लेखन्यः? एषा तिस्रः लेखन्यः, एतः चतस्रः लेखन्यः, एता कति लेखन्यः? एता चतस्रः लेखन्यः। भो दर्शका, भवन्तः अपि वदन्तु, एतः कति लेखन्यः? एता चतस्रः लेखन्यः। शोभनम्। एतत् एकं फलम्, एतत् एकं फलम्,
एतानि त्रीणि फलानि, एतानि कति फलानि? एतानि त्रीणि फलानि। एतानि चत्वारि फलानि, एतानि कति फलानि? एतानि चत्वारि फलानि। यदा बहूनि फलानि भवन्ति तदा बहुवचनं। किं भवति? बहुवचनं। बहुवचनं। फलं पतति, फलं पतति, फलानि पतन्ति। भवान् उत्तिष्ठतु, आगच्छतु। एषः एकः छात्रः, एषः एकः छात्रः। भवान् उत्तिष्ठतु, भवान् उत्तिष्ठतु, समीपे आगच्छन्तु। एते त्रयः छात्राः, एते पठन्तु। एते त्रयः छात्राः पठन्ति। छात्राः किं कुर्वन्ति? गच्छन्तु। छात्राः गच्छन्ति। छात्राः किं कुर्वन्ति? छात्राः गच्छन्ति। छात्राः उपविशन्ति। अत्र आगच्छतु। एषा एका छात्रा, एषा एका छात्रा। अत्र आगच्छतु। भवतीपि अत्र आगच्छतु। एताः छात्राः, एताः काः? एताः छात्राः। लिखन्तु। छात्राः लिखन्ति। छात्राः किं कुर्वन्ति? छात्राः लिखन्ति। भो दर्शकाः, भवन्तः अपि वदन्तु। छात्राः किं कुर्वन्ति? छात्राः लिखन्ति। बहु शोभनं। गच्छन्तु। छात्राः गच्छन्ति। छात्राः गच्छन्ति। छात्राः उपविशन्ति। बहु सम्यक्, समीचीनम्। अधुना अहं वदामि, भवन्तः तत्र बहुवचने वदतु। गजः गच्छति। गजाः गच्छन्ति। बहु सम्यक्। चटका कूजति। चटकाः कूजन्ति। चटका कूजति, चटकाः कूजन्ति। काकः वदति। काकः वदन्ति। बहु सम्यक्। एवमेव अहं पठामि, वयं पठामः। अहं पठामि, वयं पठामः। अहं पश्यामि, वयं पश्यामः। भो दर्शकाः, भवन्तः अपि वदन्तु। अहं पश्यामि, वयं पश्यामः। अहं लिखामि, वयं लिखामः। अहं खादामि, वयं खादामः। गायकः गायति, गायकः गायन्ति, गायकः गायति, गायकाः गायन्ति। बहु सम्यक्। गायिकाः गायन्ति, गायिकाः गायन्ति। गायिका गायति, गायिकाः गायन्ति। गायिका गायति, गायिकाः गायन्ति। नायकः नृत्यति, नायकः नृत्यन्ति। बालकः पठति, बालकाः पठन्ति। बालिका पठति, बालिकाः पठन्ति। एवम् एव भवान्, भवन्तः, भवती, भवत्यः। भवान् लिखति, भवन्तः लिखन्ति। बहु शोभनं। बहु दर्शकाः, भवन्तः अपि वदन्तु। भवान् पठति, भवन्तः पठन्ति। भवान् पिबति, भवन्तः पिबन्ति। एवमेव। भवती लिखति, भवत्याः लिखन्ति। भवत्यः लिखन्ति। भवती पश्यति, भवत्याः पश्यन्ति। भवत्यः पश्यन्ति। भवती खादति, भवत्याः खादन्ति। बहु शोभनं। सम्प्रति एकं गीतं। पाठका पठन्ति, लेखका लिखन्ति संस्कृतम्। बालका स्मरन्ति, बालिकाः वदन्ति संस्कृतम्। नायका नयन्ति, गायिकाः गदन्ति संस्कृतम्। वाचकाः ब्रुवन्ति, दर्शकाः ध्वनन्ति संस्कृतम्। शिक्षकाः नुदन्ति, शिक्षिकाः दिशन्ति संस्कृतम्। सम्पन्नेयं कक्षा आगामि सप्ताहे पुनः मिलिष्यामः। तावत् पर्यन्तं नमस्कारः। एकः मेघः, बहवः मेघाः, आह्लादकः मेघः, वृष्टिकारकाः मेघाः। रेखे किमिदं? शिक्षणे श्रुतवचनदिशा अभ्यसनम् आहुस्विद् मरुभूमौ मेघागमन सौभाग्यम् अनायासं च वृष्टिकारकाः मेघालये मेघाः इति स्मरणं वा? अहं तु मेघं नहि मेघान् आह्वयामि। मेघाह्वानं वर्षणाय अत्र? नहि मेघयुतं स्पर्धागीतं स्मारयामि। एवं
दर्शकाः भवद्भिः स्पर्धागीतं तु स्मृतमेव स्यात्, तच्च गीतमासीत् गीतस्यास्य अनुवादकेषु अद्यतनस्पर्धा विजेतृरूपेण चितोऽस्ति श्रीमान् गौरीशः। वर्षन्तु मेघा मेघा वर्षन्तु मेघा मेघा वर्षन्तु मेघा वर्षन्तु वर्षन्तु मेघा मेघा वर्षन्तु मेघा मेघा वर्षन्तु मेघा वर्षन्तु मधुरं च सहजं चास्ति वर्षायाः बिन्दुरस्ति निष्टं कवोष्णं च वर्षाया स्पर्शनं मधुरं च सहजं चास्ति वर्षायाः बिन्दुरस्ति निष्टं कवोष्णं च वर्षाया स्पर्शनं जले स्थले चल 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 जले स्थले चल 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 मेघा वहञ्चल वर्षन्तु वर्षन्तु मेघा मेघा वर्षन्तु मेघा मेघा वर्षन्तु मेघा वर्षन्तु गिली गिली गिलिया हा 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 क्लीना क्लीना मृतिका रे जलगृह निर्माणं करिष्यामः हरितं माम्रस्य शाखा सम्मिल्य दोलयिष्यामः गौरीशवर्य भूयो भूयोऽभिनन्दनं भवतः सुन्दरतमानुवाद प्रेषणाय। किमस्ति अग्रिमं स्पर्धागीतं? प्रकृतिपरं वा व्यक्तिपरं वा? स्वातन्त्र्यदिवसः आसन्नप्रायः, तर्हि प्रकृतिवैविध्यमयम् अस्मदीयभारतमाधृत्य भारत हमको जान से प्यारा है इदं विद्यते राष्ट्रभक्तिमयं नूतनस्पर्धागीतम्। भारत हमको जान से प्यारा है, सबसे न्यारा गुलिस्तां हमारा है। सदियों से भारत भूमि दुनिया की शान है, भारत माँ की रक्षा में जीवन कुर्बान है। भारत हमको जान से प्यारा है, सबसे न्यारा गुलिस्तां हमारा है। दर्शकाः गीतस्यास्य मौलिकानुवादप्रेषणाय अन्तिमावधिरूपेण निर्धारितोऽस्ति आगामी स्वातन्त्र्यदिवसः, अस्य मासस्य 15 दिनाङ्कः। तदनु स्पर्धाविजेतुर्नाम च एतन्मासीये 20 दिनाङ्के समुद्घोषयिष्यते, तर्हि त्वरन्तां भवन्तः। सम्प्रति च क्रमः समागतः भवत्प्रेषितपत्राणाम् उल्लेखस्य। प्रथमं पत्रमस्ति ओडिशातः डॉक्टर हरेशंकर मेहरस्य। असौ ब्रूते यद् विगता वार्तावली मया विलोकिता आधुनिक कविवरेण प्रोफेसर डॉक्टर हरिदत्त शर्मा महोदयेन सह साक्षात्कारः विशेष रुचिकरः अभिनन्दनीयः, संस्कृत शिक्षण कार्यक्रमोऽपि आकर्षणीयः। द्वितीयं च पत्रं प्रेषितमस्ति मधुसूदन महापात्रेण
असौ विज्ञापयति यत् भवताम् उपस्थापनं मनोरञ्जकं, भाषा च अभिनन्दनीया अस्ति। आचार्य हरिदत्तस्य गौरवं, काव्यं च अभिनन्दामि। अत्र भवतां दर्शकानाम् उत्साह परामर्शोल्लेखैः अनयैव रीत्या प्रवर्ध्येत इयं वार्तावली। परम् अधुना तु समापतिता अस्याङ्कस्य समापनवेला। तर्हि प्रियदर्शकाः अनुज्ञापयन्तु अस्मान् अत्र पुनर्मेलनाय। तावच्च सदा विलसन्तु, संस्कृतं च समविव्यहरन्तु। नमो नमः। श्याम श्यामराकातस्यां तस्यां रात्रौ अयं मेघ वर्षिष्यति। विथमिथ्यां मामन्विष्यति मेघ गर्जनात् परं वर्षिष्यति। गृहं परिसरं प्राङ्गणम् अथ च जलप्रपात। विस्मरमां सर्वे प्रक्षन्ति नो चेत्। अयि गताहं वहन्ति वहन्ति गताहम्, अयो त्वा गताहं हि उक्त्वा गताहम्।